अग्ने वर्चो विहवे स्वस्त्वयन्त्वेन्धाना स्तनवं पुषेम मह्यं नमन्तां राजषट्तया दक्षेण प्रतनाजयेम मम देवा विहवे सन्तु सर्वा इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमरुगो वामस्तु मह्यं वात आपवतां कामेऽस्मिन् दितिः दैव्या होतारावनशिन्तपूर्वैरिष्टस्याम तनुवा सुवीरा पूर्वोक्त एवं वन विशेषणविशिष्टायां श्रीमान् श्रीमतः गोत्रोद्भवस्य गोत्रमण्डि बुधनकुल गोत्रोद्भवस्य सुधाकरनामधेयस्य अनितानामधेयस्य लिखितनामधेयस्य भारतीनामधेयस्य सह कुटुम्बन्तः पैडिकुल गोत्रोद्भवस्य नागेश्वरो नामधेयस्य लक्ष्मीनामधेयस्य साईरोहितनामधेयस्य सत्यवती नामधेयस्य सह कुटुम्बान्ततः सह कुटुम्बानां सह बान्धवानां क्षेमस्थैर्य धैर्य विजय वयायुरारोग्यैश्वर्यावृद्ध्यर्थं श्री पुण्यलिङ्गेश्वर सम्पूर्ण अनुग्रह करुणाकटाक्षवीक्षणावलसिद्ध्यर्थम् अर्चन पूजाञ्च करिष्ये। ओम निद्रपतये नमः निद्रपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः श्री पुण्यलिङ्गेश्वर स्वामी देवतायै नमो नमः। అమ్మా నాన్న అనాథాశ్రమంలో జీవిస్తున్న 600 మంది అనాథులకు జరుగుతున్న నిత్యాన్నదానానికి మానవత్వంతో సాయమందించిన మీకు కృతజ్ఞతలు తెలుపుతూ మీరు మీ కుటుంబం ఎల్లవేళలా బాగుండాలని శ్రీ పుణ్యలింగేశ్వర స్వామిని సేవాశ్రమం వేడుకుంటుంది.